लक्ष्मी चाग्रतपातु कमला पातु पृष्ठताः नायनीशिषदेशे सर्वाङ्गे श्रीस्वरूपी रामपत्नी तु प्रत्यङ्गे रामेश्वरी सदावतु विशालाक्षि योगमाया कौमारी चक्रिणी तथा जयदात्री धनदात्री धत्रि पाशाक्षमालिनी शुभ हरि प्रिया हरिमा करी महोदरी उष्णपरायण दे दात्री शुभङ्कल सुखदा मोक्षदा देवी चित्रकूट निवासी भयम् हरतु बतानां भवबन्धं विमुचतु कवचम् महापुण्यं यत्पटे भक्तिसंयुतः त्रिसंज्ञमेव संयम् वा मुच्यते सर्वसङ्कट कवचस्यास्य पठनं धनपुत्रविवर्तनं भीतिविनाशमं चैव त्रिशुलोकेषु कीर्तितम् भुजपत्रे समालिक्य कोचनाकुकुमेरतु धारणार्दलदेशे च सर्वशिल्पिभविष्यति अपुत्रो लभते पुत्रं दनाती लभते धनं मोक्षापि मोक्षमाप्नोति कवचस्य प्रसादता। गर्भिः लभते पुत्रं वन्द्या च गर्भिणी भवेत् धारेदधिकम्पे च अथवा वामबाहुके यः पटेर्नियतो भक्त्या स एव विष्णुवद्भवे मृत्युव्याधिभयं तस्या नास्ति चिन्महीतले पठेद्वा पाठयेद्वापि शृणुयात् श्रावयेदपि सर्वपापविमुक्तस्तु लभते परमा गतिं सङ्कटे पदे घोरे तथा च गृहमेवनी राजद्वारे जय माति निश्चितम् अपुत्रा च तथा वन्द्य सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनम् शृणुयाद्या शुद्धबुद्ध्या द्वम् आसौ सर्वाङ्कामानवाप्नोति सर्वबन्धादिमुच्यते मृतवत्सा जीवत्स हिमासंशवं यदि भोमीरोगादिमुच्येत पठनं मासमत्यतः लिखित्वा रू च च अथवा ताडपत्र

सर्वो देवीश्वरीशरी सदा लक्ष्मी भक्तानुग्रहकारी धारके पातकै जयवा निश्चला निवास कृपम इति श्री लक्ष्मी कवचम्